रक्षि देव्यम्ब तवार्द्रदृष्ट्या मूकस्वयं मूककविर्यथासीत् तथा कुरु त्वं परमेश जाये त्वत्पादमूले प्रणतं दयार्द्रे। उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरी उत्तिष्ठ जगदाधारे त्रैलोक्यं मङ्गलं कुरु। शृणोषि कश्चिद्ध्वनिरुत्थितोऽयं मृदङ्गभेरीपटहानकानां वेदध्वनिं शिक्षितभूसुराणां शृणोषि भद्रे कुरु सुप्रभातम्। शृणोषि भद्रे ननु शङ्खघोषं वैतालिकानां मधुरं च गानम्। शृणोषि मातपिककुक्कुटानां ध्वनिं प्रभाते कुरु सुप्रभातम्। मातर्निरीक्ष्य वदनं भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयं प्रविष्टः। द्रष्टुं त्वदीयवदनं भगवान् दिनेशो ह्यायाति देवि सदनं कुरु सुप्रभातम्। पश्याम्ब केचिद्धृतपूर्णकुम्भाः केचिद्दयार्द्रे धृतपुष्पमालाः काचिच्छुभाङ्ग्यो ननुवाद्यहस्ताः तिष्ठन्ति तेषां कुरु सुप्रभातम्। भेरी मृदङ्गपणवानकवाद्यहस्ताः स्तोतुं महेश दयिते स्तुतिपाठकास्त्वां तिष्ठन्ति देवि समयं तव काङ्क्षमाणा ह्युत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातम्। मातर्निरीक्ष्य वदनं भगवान् त्वदीयं नैवोत्थितः शशिधिया शयितस्तवाङ्के सम्बोधयाशु गिरिजे विमलं प्रभातम्। जातं महेश दयिते कुरु सुप्रभातम्। अन्तश्चरन्त्यास्तव भूषणानां झल् झल् ध्वनिं नूपुरकङ्कणानां श्रुत्वा प्रभाते तव दर्शनार्थी द्वारि स्थितोऽहं कुरु सुप्रभातम्। वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासना रम्भा त्वं वरडम्बरं गिरिसुता गङ्गा च गङ्गाजलम्। काली ताळयुगं मृदङ्गयुगलं बृन्दा च नन्दा तथा नीला निर्मलदर्पणधृतवती तासां प्रभातं शुभम्। उत्थाय देवि शयनात् भगवान् पुरारिः स्नातुं प्रयाति गिरिजे सुरलोकनद्याम्। नैको हि गन्तुमनघे रमते दयार्द्रे ह्युत्तिष्ठ देवि शयनात् कुरु सुप्रभातम्। पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः पठन्ति वेदान् भगवस्तवाग्रे तेषां जनानां कुरु सुप्रभातम्। लावण्यशेवधिमवेक्ष्य चिरं त्वदीयं कन्दर्पदर्पदळनोऽपि वशं गतस्ते कामारिचुम्बितकपोलयुगं त्वदीयं द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। गाङ्गेयतोऽयमवगाह्य मुनीश्वरास्त्वां गङ्गाजलैः स्नपयितुं बहवो घटांश्च धृत्वा शिरस्सु भवतीमभिकाङ्क्षमाणाः द्वारि स्थिता हि वरदे कुरु सुप्रभातम्। मन्दारकुन्दकुसुमैरपि जातिपुष्पैः मालाकृता विरचितानि मनोहराणि। माल्यानि दिव्यपदयोरपि दातुमम्ब तिष्ठन्ति देवि मुनयः कुरु सुप्रभातम्। काञ्चीकलापपरिरम्भनितम्बबिम्बम् काश्मीरचन्दनविलेपितकण्ठदेशम् कामेशचुम्बितकपालमुदारनासा द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। मन्दस्मितं विमलचारु विशालनेत्रम् कण्ठस्थलं कमलकोमलगर्भगौरम् चक्राङ्कितं च युगलं पदयोर्मृगाक्षी द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। मन्दस्मितं त्रिपुरनाशकरं पुरारेः कामेश्वरप्रणयकोपहरं स्मितं ते मन्दस्मितं विपुलहासमवेक्षितुं ते मातस्थिताः वयमये कुरु सुप्रभातम्। माता शिशूनां परिरक्षणार्थं न चैव निद्रावशमेति लोके माता त्रयाणां जगतां गतिस्त्वं सदा विनिद्रा कुरु सुप्रभातम्। मातर्मुरारिकमलासनवन्दिताङ्घ्र्याः हृद्यानि दिव्यमधुराणि मनोहराणि श्रोतुं तवाम्ब वचनानि शुभप्रदानि द्वारि स्थिताः वयमये कुरु सुप्रभातम्। दिगम्बरो ब्रह्मकपालपाणिः विकीर्णकेशफणिवेष्टिताङ्गः तथापि मातस्तव देवि सङ्गात् महेश्वरो भूत् कुरु सुप्रभातम्। अयि तु जननि दत्तस्तन्यपानेन देवी द्रविडशिशुरभूद्वैज्ञानसम्बन्धमूर्तिः द्रविडतनय भुक्तक्षीरशेषं भवानी वितरसि यदि मातः सुप्रभातं भवेन्मे। जननि तव कुमारस्तन्यपानप्रभावात् शिशुरपि तव भर्तुः कर्णमूले भवानी प्रणवपदविशेषं बोधयामास देवी यदि मयि च कृपा ते सुप्रभातं भवेन्मे। त्वं विश्वनाथस्य विशालनेत्रा हालास्यनाथस्य नु मीननेत्रा एकाम्रनाथस्य नु कामनेत्रा कामेशजाये कुरु सुप्रभातम्। श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये त्वत्पादभक्तिभरितफलपुष्पपाणिः एकाम्रनाथ दयिते तव दर्शनार्थी तिष्ठत्ययं यतिवरो मम सुप्रभातम्। एकाम्रनाथ दयिते ननु कामपीठे सम्पूजितासि वरदे गुरुशङ्करेण श्रीशङ्करादिगुरुवर्य समर्चिताङ्घ्रिं द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम्। दुरितशमनदक्षौ मृत्युसन्त्रासदक्षौ चरणमुपगतानां मुक्तिदौ ज्ञानदौ तौ अभयवरदहस्तौ द्रष्टुमम्बस्थितोऽहं त्रिपुरदळनजाये सुप्रभातं ममार्ये। मातस्त्वदीयचरणं हरिपद्मजाद्यैः वन्द्यं रथाङ्गसरसीरुहशङ्खचिह्नं द्रष्टुं च योगिजनमानसराजहंसं द्वारि स्थितोऽस्मि वरदे कुरु सुप्रभातम्। पश्यन्तु केचिद्वदनं त्वदीयं स्तुवन्तु कल्याणगुणांस्तवान्ये नमन्तु पादाब्जयुगं त्वदीयाः द्वारि स्थितानां कुरु सुप्रभातम्। केचित् सुमेरोः तुङ्गे केचिद्मणिद्वीपवरे विशाले पश्यन्तु केचित् त्वमृताब्धिमध्ये पश्याम्यहं त्वामिह सुप्रभातम्। शम्भोर्वामाङ्कसंस्थां शशिनिभवदनां नीलपद्मायताक्षीं श्यामाङ्गां चारुहासां निबिडतरकुचां पक्वबिम्बाधरोष्टीं कामाक्षीं कामदात्रीं कुटिलकचभरां भूषणैर्भूषिताङ्गीं पश्यामः सुप्रभाते प्रणतजनिमताम् अद्य नः सुप्रभातम्। कामप्रदा कल्पतरुर्विभासि नान्या गतिर्मे ननु चातकोऽहम् वर्षस्य मोघः कनकाम्बुधाराः काश्चित्तु धाराः मयि कल्पयाशु। त्रिलोचनप्रियां वन्दे वन्दे त्रिपुरसुन्दरीं त्रिलोकनायिकां वन्दे सुप्रभातं ममाम्बिके। कामाक्षि देव्यम्ब तवार्धदृष्ट्या कृतं मयेदं खलु सुप्रभातम्। सद्यः फलं मे सुखमम्ब लब्धं तथा च मे दुःखदशा गता हि। ये वा प्रभाते पुरतस्तवार्ये पठन्ति भक्त्या ननु सुप्रभातम् शृण्वन्ति ये वा त्वयि बद्धचित्ताः तेषां प्रभातं कुरु सुप्रभातम्।